अन्य अन्य कापि आगच्छति वा? जयश्री महोदय आगच्छति न वा इति एकवारं पृच्छतु कापि। अस्तु, तर्हि वर्गः आरभ्यते सम्प्रति। रघुवंशमहाकाव्यम् अस्माभिः पठ्यमानम् आसीत्। तत्र प्रायः 15 श्लोकाः आहन्य, क्षम्यतां 14 श्लोकाः सञ्जाताः। इतः परम् अस्माभिः 15 श्लोकात् पठनीयमस्ति। गृहकार्यमासीत् किमपि? गृहकार्यं नासीत् तर्हि अस्तु, अत्रैव गृहकार्यं क्रियते। पश्यतु तर्हि 15 श्लोकः अयम्। आकारसदृश प्रज्ञया सदृशागमः, आगमैः सदृशारम्भः, आरम्भसदृशोदयः। अस्माभिः आदितः आदौ मङ्गलाचरणं, रघुवंशमहाकाव्यस्य मङ्गलाचरणं, कवेः महात्म्यवरकवेः अस्माभिः स्वसामर्थ्यप्रकटनं कथं कृतवान् कविः इति दृष्टमस्ति। ततः परम् अस्य ग्रन्थस्य कः अधिकारी इत्यपि अस्माभिः दृष्टमस्ति। ततश्च अन्ते सम्प्रति महाकाव्यम् आरब्धमस्ति। रघूनां कुलवर्णना आरब्धा अस्ति। तत्रैव रघुवंशीय नृपाणाम् आद्यः नृपः सः एव जगतः आद्यः नृपः आसीत् इति वैवस्वतो मनुर्नाम इत्यस्मिन् श्लोके अस्माभिः दृष्टमस्ति। वैवस्वतो मनुर्नाम माननीय मनीषिणाम् आसीत् महीक्षितामाद्यः प्रणवश्छन्दसाम् इव इति श्लोकेन अस्माभिः दृष्टमस्ति। वैवस्वतः मनुः सः एव आद्यः राजा आसीत् अस्य जगतः। एवं रघुवंशीयाः नृपाः सूर्यात् उत्पन्नाः, अतः एव वैवस्वतः इति उच्यन्ते। रामस्य कुलं किमस्ति? सूर्यकुलम् अस्ति। सूर्यवंशे ते उत्पन्नाः। विवस्वान् इति विवस्वत् प्रातिपदिकमस्ति, तस्य प्रथमैकवचने विवस्वान् इति भवति। तस्य पौत्रः इति वैवस्वतः इति भवति। वैवस्वतः प्रथमैकवचने। एवं नाम विवस्वतः जाताः तस्मिन् कुले भवाः। सः वैवस्वतः मनुः सः एव आद्यः राजा आसीत्। यथा छन्दसां प्रणवः, छन्दसां वेदानां प्रणवः ओंकारः यथा आद्यः, तथैव सः वैवस्वतः मनुः अपि महीक्षितां नाम पृथिवीश्वराणाम् आद्यः आसीत् इति अस्माभिः दृष्टमस्ति। तत्रैव तस्मिन्नेव कुले दिलीपो नाम राजेन्दुः अजातः इति अस्माभिः दृष्टमस्ति। जातः
तदन्वये शुद्धिमति प्रसूत शुद्धिमत्तरः इत्यस्मिन् श्लोके अस्माभिः दृष्टमस्ति। अधुना तस्यैव दिलीपस्य गुणवर्णना क्रियते। वस्तुतः न केवलं दिलीपस्य अपितु अग्रिम ग्रंथ प्रकटेन संपूर्णस्यापि रघुवंशीय नृपाणां गुणवर्णना क्रियते, न केवलं दिलीपस्य। अतः तत्र दृश्यते अस्माभिः व्यूढरस्क वृषस्कन्ध इत्यादिना दिलीपस्य महात्म्यं कीर्तितमस्ति। तत्रैव अस्माभिः सम्प्रति सः एव दिलीपः कथम् आसीत् इति गुणवर्णना प्रसंगे कश्चित् श्लोकः अस्ति। आकार सदृश प्रज्ञः प्रज्ञया सदृश सदृशागमः आगमैः सदृशारम्भः आरम्भैः सदृश सदृशोदयः। सः दिलीपः कथम् आसीत् इति चेत् उच्यते आकार सदृशः प्रज्ञः। सः आकारेण सदृशी प्रज्ञा यस्य सः आकार सदृश प्रज्ञः। आकार नाम तस्य शारीरी आकृतिः यथा आसीत् तथैव तस्य प्रज्ञा अपि आसीत्। शरीर आकृति कथम् आसीत् इति पूर्वम् उक्तमस्ति। व्यूढरस्कः वृषस्कन्धः शालप्रांशुर्महाभुजः इत्यादिना अस्माभिः तस्य शरीराकृतिः कथम् आसीत्। शालप्रांशुर्महाभुजः, शालप्रांशुः तादृश उन्नतः शरीरधारी आसीत् सः। एवं अनेन श्लोकेन तद् उक्तमस्ति। अधुना तादृशी एव प्रज्ञा तस्य आसीत्। ततः उच्यते आकार सदृश प्रज्ञः। आकारेण, आकारं नाम तत्र शरीराकृतिः, तादृश शरीराकृत्या सदृशी प्रज्ञा यस्य सः आकार सदृश प्रज्ञः। सः कः? स च दिलीपः। स दिलीपः आकार सदृश प्रज्ञः आसीत्। एवं यस्य तस्य शारीरिक सामर्थ्यं यथा आसीत् तद्वदेव तीक्ष्णाधिः अपि आसीत् इति द्योतयितुम् एवम् उच्यते आकार सदृश प्रज्ञः। अस्तु, प्रज्ञा भवतु नाम नैकेषां प्रज्ञा तिष्ठति, परन्तु अध्ययन काले तादृश प्रज्ञया किमपि कार्यं कर्तुं न शक्नुवन्ति। प्रज्ञायाः व्यवहारः तैः कर्तुं, प्रज्ञायाः व्यवहारः कर्तुं तत्तत् जनैः न शक्यते। तर्हि दिलीपः तथा आसीत् किम्? नाम तस्य शारीरिक सामर्थ्यमपि आसीत्, तीक्ष्णाधिः अपि आसीत्, परन्तु अध्ययनवेलायां तादृश्याः धियः व्यवहारः एव तेन न कृतः इति। तथा आसीत् वा इति चेत् तथा नासीत्। अतः उच्यते प्रज्ञया सदृशागमः। आगमः नाम शास्त्र परिश्रमः, शास्त्र ग्रहणम्। तर्हि प्रज्ञया सदृशागमः, प्रज्ञया एव सदृशः आगमः यस्य सः प्रज्ञया सदृशागमः। प्रज्ञया सदृश प्रज्ञया सदृशागमः सः आसीत्। सः प्रज्ञया सदृशागमः। यथा प्रज्ञा आसीत् तादृश एव शास्त्र परिश्रमः तस्य आसीत्। अतः शास्त्रे परिश्रमं कृतवान्, अतः तथा एव शास्त्र ग्रहणमपि तेन कृतम् इति ज्ञायते। तर्हि आकार सदृश प्रज्ञः प्रज्ञया सदृशागमः। अस्तु, शास्त्रमपि सम्यक् तेन पठितं, तस्य शारीरिकं सामर्थ्यमपि सम्यक् अस्ति, तीक्ष्णाधिः अपि अस्ति। तथैव तेन शास्त्र परिश्रमं कृत्वा सम्यक् शास्त्रेषु पाण्डित्यमपि अर्जितवान्। परन्तु शास्त्र पाण्डित्यार्जनं कृत्वापि बहवः किं दृश्यन्ते, यत् कार्यं न कुर्वन्ति, तत् शास्त्रोक्तं कार्यं न आचरन्ति। तर्हि अयं तथा आसीत् किम् इति चेत् तथापि नासीत् इति द्योतयितुम् इति ज्ञापयितुम् उच्यते आगमैः सदृशारम्भः। आगमैः सदृशारम्भः, आगमैः नाम शास्त्रैः, सदृशः एव आरम्भः।
आरंभः नाम कर्म यस्य सः सदृशा आगमैः सदृशारम्भः आसीत्। यथा तेन शास्त्रग्रहणं कृतवान्, क्षम्यताम् एकवारं अन्तर्जाल संयोगः विच्छिन्नः अस्ति, अहम् एकवारं दृष्ट्वा आगच्छामि। आगमैः सदृशारम्भः। तर्हि तेन शास्त्राध्ययनमपि कृतमस्ति, शास्त्रग्रहणं कृतमस्ति, एवं च शास्त्रैः यथा आरम्भः उक्तः तथैव तस्य आगमैः सदृशारम्भः सः आसीत्। तस्य आरम्भः कार्यं शास्त्रानुगुणम् आसीत्। शास्त्रेण यथा कार्यं यथा कर्म प्रतिपादितमस्ति तथैव तेन शास्त्र प्रतिपादितं कर्म आचरति स्म, तथा सः आसीत्। अतः उच्यते आगमैः सदृशारम्भः। आगमैः सदृशारम्भः, आगमैः सदृशः आरम्भः कर्म यस्य सः आगमैः सदृशारम्भः। आरम्भः इत्यत्र आरभ्यते इति आरम्भः, आरभ्यते इति कर्मणि अत्र प्रत्यय अस्ति, अतः आरम्भः नाम कर्म। एवं आगमैः सदृशारम्भः स आसीत्, एवं च आरम्भ सदृशोदयः। आरम्भेन नाम यथा कार्य आरम्भः कार्येन, तथैव तस्य उदयः नाम फलनिष्पत्तिः फलसिद्धिः उदयः। यथा आरम्भः यथा कार्यारम्भः कार्यं, तथैव तस्य फलमपि तेन प्राप्तम् आसीत् इति अनेन श्लोकेन उच्यते।
आकार सदृश प्रज्ञः प्रज्ञया सदृशागमः आगमैः सदृशारम्भः आरम्भ सदृशोदयः उदयः नाम आरम्भेन सदृशः उदयः यस्य सः आरम्भ सदृशोदयः नाम यथा कर्म तथा फलसिद्धिरपि तस्य आसीत्। अवगतम्? तर्हि आकार सदृश प्रज्ञः सः कथम् आसीत्? सः आकार सदृश प्रज्ञः आसीत्। यथा तस्य शारीरिकी आकृति आसीत् तद्वत् एव प्रज्ञा अपि आसीत्, तादृशी एव प्रज्ञा आसीत्। सम्प्रति लोके किं दृश्यते? प्रायेण अस्माभिः एतत् परिलक्षितमस्ति। यः जनः शरीर दृष्ट्या तथा सामर्थ्यवान् तथा समर्थः अस्ति तर्हि तस्य बुद्धि विकासः तथा न जातः। यस्य च बुद्धि विकासः तथा जातः तस्य शारीरिकं तथा सामर्थ्यं न दृश्यते। सामर्थ्यं नाम तथा शरीर आकृतिः न दृश्यते। कस्यचित् बुद्धिः अस्ति चेदपि पठने श्रमः न क्रियते। एवं बहुत्र अस्माभिः दृष्टमस्ति तद्वत्, परन्तु सः तथा नासीत्। सः दिलीपः तथा नासीत्। तस्य यथा शारीरिक आकृतिः आसीत् तादृशी एव प्रज्ञा आसीत्। तथा एव तेन शास्त्राध्ययनं कृतवान्, शास्त्राध्ययनं कृतं। तथैव तेन कार्यारम्भोऽपि क्रियते, कार्यं क्रियते। एवञ्च यथा कार्यं क्रियते तद्वत् सः फलमपि आप्नोति इति अनेन श्लोकेन उच्यते। श्लोकार्थः अवगतः न वा इति एकवारं पश्यन्तु। श्लोकार्थः अवगतः खलु? अपरः श्लोकः अस्ति षोडशः श्लोकः अयम्। भीमकान्तैर्निरपगुणैः स बभूव उपजीविनाम् अदृश्यश्चाभिगम्यश्च यादो रत्नैरिवार्णवः। सः दिलीपः पुनः कथमासीत् इति चेदुच्यते भीमकान्तैः नृपगुणैः सह बभूव उपजीविनाम् अदृश्यश्चाभिगम्यश्च यादो रत्नैरिवार्णवः। भीमकान्तैः नृपगुणैः सह बभूव उपजीविनाम् अदृश्यः च अभिगम्यः च यादो रत्नैः इव अर्णवः। सः इत्युक्ते सः राजा दिलीपः उपजीविनाम्, उपजीविनः के आश्रितानाम्, उपजीविनाम् नाम आश्रितानाम् नाम दिलीपाश्रिताः ये जनाः ते दिलीपाश्रिताः। सः ते तेषाम् उपजीविनाम् नाम आश्रितजनानां सः दिलीपः अदृश्यः अभिगम्यश्च बभूव। अदृश्यः अपि बभूव अभिगम्यः अपि बभूव। केन इति चेत् भीमकान्तैः अपि च नृपगुणैः
सः दिलीपः उपजीविनाम् आधृष्यः अभिगम्यश्च बभूव। केन प्रकारेण इति चेत् यादोरत्नैः अर्णवः इव इति उपमा इति एवं अन्वयः अस्ति। सः दिलीपः उपजीविनाम् आधृष्यः अभिगम्यश्च बभूव केन इति चेत् भीमकान्तैः नृपगुणैः। कथम उपमा दीयते अत्र यथा यादोरत्नैः अर्णवः अधृष्यः अभिगम्यश्च बभूव तद्वत् दिलीपोऽपि भीमकान्तैः अपि च नृपगुणैः उपजीविनाम् अधृष्यः अभिगम्यश्च बभूव। अधृष्यः नाम अनभिगम्यः। अधृष्यः नाम अनभिगम्यः। न दृश्यः इति दर्शितुं योग्यो दृश्यः, न दृश्यः इति अदृश्यः। अत्र अदृश्यः अदृश्य इति उभयतः लिखितमस्ति। अदृश्यः इति स्यात्। अदृश्यः अभिगम्यश्च। तर्हि अदृश्य दृश्यः नाम दर्शितुं प्राप्तुं योग्यः इति दृश्यः, प्राप्तुं न योग्यः इति अदृश्यः। अदृश्यः नाम अनभिगम्यः, अनभिभवनीयः, अनभिगम्यः, गन्तुम् अयोग्यः। तर्हि दिलीपः गन्तुम् अयोग्यः नाम आश्रयितुम् अयोग्यः आसीत्, आश्रयितुम् अयोग्यः आसीत्। केषाम् उपजीविनां नाम आश्रितजनानां। दिलीपम् आश्रयन्ते ये जनाः तेषाम् आश्रितजनानां दिलीपः अदृश्यः अनभिगन्तव्यः आसीत्, अनभिभवनीयः आसीत्, आश्रयितुम् अयोग्यः आसीत्। कुतः? तर्हि भीमकान्तैः। भीमकान्तैः, भीमः नाम भयंकरः, कान्तः नाम गुणः। तर्हि भीमाश्च ते कान्ताः, भीमकान्ताः ते हि भीमकान्तैः नाम तस्य भयंकर गुणैः क्रोधादिभिः। भीमकान्तैः अत्र अन्वयः भिन्नतया अस्ति। अत्र भीमश्च असौ कान्तः इति भीमकान्तः इति नास्ति। भीमाः भीमाश्च कान्ताश्च इति भीमकान्ताः तैः भीमकान्तैः। भीमकान्तैः इति पदं नृपगुणैः इत्यत्र विशेषणमस्ति। भीमकान्तैः इति पदं नृपगुणैः इत्यत्र विशेषणमस्ति। नृपस्य गुणः इति नृपगुणः, नृपस्य गुणाः इति नृपगुणः तैः नृपगुणैः नाम राजगुणैः। नृप नाम राजा, तर्हि राजगुणैः तस्यैव विशेषणमस्ति भीमकान्तैः। अत्र भीमाश्च कान्ताश्च इति द्वन्द्वसमासः भीमकान्ताः तैः भीमकान्तैः। अत्र यद्यपि भीमकान्ताः इति एकमेव पदमस्ति तथापि अत्र नृपगुणैः इत्यत्र युगपत्तया भीमकान्तैः इत्यस्य अन्वयः न भवति, किन्तु पृथक्तया एव अन्वयः भवति। तेन भीमैः नृपगुणैः अपि च कान्तैः नृपगुणैः एवं अत्र अन्वयः स्वीकार्यः। अवगतम्? अयं वस्तुतः असमर्थ समासः अस्ति, परन्तु बहुत्र व्याकरणेपि बहुत्र अस्ति, सूत्रादिषु अपि बहुत्र लभ्यते एवं साहित्येपि प्रयोगः अस्ति। भीमकान्तैः नाम भीमैः नृपगुणैः अपि च कान्तैः नृपगुणैः। भीमैः नाम भयंकरैः नृपगुणैः। नृपस्य बहवः गुणाः भवन्ति। यदा सः क्रुद्धः भवति तदा सः दण्डयति, सोऽपि नृपस्य गुणः एव। तर्हि भयंकरैः नृपगुणैः। कान्ताः नाम मनोहराः, अपि च मनोहरैः नृपगुणैः। तर्हि भीमैः नृपगुणैः सह उपजीविनाम् आश्रितजनानाम् अदृश्यः आसीत् नाम अनभिगन्तव्यः आसीत्, अनभिभवनीयः आसीत्। अवगतम्? अपि च सः अभिगम्यः, अभिगन्तुं योग्यः अपि आसीत्।
आश्रयी जनानाम् अभिगम्यः अपि आसीत्। कुतः इति चेत् कान्तैः नृपगुणैः, कान्तैः नृपगुणैः नाम मनोहर नृपगुणैः सह अभिगम्यः अपि आसीत्। तत्र उदाहरणं प्रदीयते यथा यादो रत्नैः अर्णवः अदृश्यः अपि च अभिगम्यः आसीत्। यादः नाम यादांसि जलजन्तवः इति, यादांसि नाम भयंकराः जलजन्तवः इति, तस्य यादस् इति प्रातिपदिकमस्ति तस्य। एवं यादांसि च रत्नानि च इति, यादो रत्नानि तैः यादो रत्नैः। तर्हि यादस् इति प्रातिपदिकमस्ति तस्य प्रथमा बहुवचने यादांसि इति भवति। रत्न इति प्रातिपदिकमस्ति नपुंसके, उभयमपि नपुंसके इति रत्नानि, अत्रापि द्वन्द्वसमासः। यादांसि च रत्नानि च इति यादो रत्नानि, यादस् इति तिष्ठति, यादस् इत्यस्य सकारस्य प्रक्रियायां तत्र ओकारः भवति इति यादो रत्नैः। तर्हि यादः नाम जलजन्तवः, भयंकर जलजन्तवः, रत्नं नाम बहुमूल्यानि रत्नानि अस्माभिः ज्ञायन्ते। एवं च भयंकर जन्तुवासित्वात् अर्णवः समुद्रः किम् अनभिगम्यः आसीत्, गन्तुम् अयोग्यः आसीत्, परन्तु तत्र रत्नानि अपि तिष्ठन्ति इति हेतोः समुद्रः, अर्णवः नाम किं समुद्रः, सः अभिगन्तव्योऽपि आसीत्। तद्वदेव सः राजा दिलीपः भीमैः नृपगुणैः अपि च कान्तैः नृपगुणैः उपजीवीनाम् आश्रितजनानाम् अदृश्यः अपि च अभिगम्यः आसीत् इति अस्य श्लोकस्य तात्पर्यम्। भीमकान्तैः नृपगुणैः सबभूव उपजीवीनाम् अदृश्यश्चाभिगम्यश्च यादो रत्नैरिवार्णवः। श्लोकार्थः अवगतः? श्लोकार्थः अवगतः? मम वचनं श्रूयते किम्? हेलो, श्रूयते महोदय। आम् महोदय। श्लोकार्थः अवगतः? आम् आम् महोदय। अस्तु, तर्हि अस्य
तर्हि एतद् वाक्यमस्ति भीमकान्तैः नृपगुणैः उपजीविनां यादवरत्नैः अर्णवः इव अदृश्यः अभिगम्यश्च सः बभूव। दिलीपः बभूव, सः दिलीपः एतद् वाक्यमस्ति याद भीमकान्तैः नृपगुणैः उपजीविनां यादवरत्नैः अर्णवः इव सः दिलीपः अदृश्यः अभिगम्यश्च बभूव। तर्हि अस्य कर्मणि किं भवति? एकं मया उच्यते बभूवे, तर्हि इतः पूर्वं किं भवति? कुत्र किं कस्य परिवर्तनं भवति इति उच्यताम्? भीमकान्तः इत्यत्र परिवर्तनं भवति वा? एतत् कर्मणि किं भवति इति उच्यताम्? सरलार्थः लेखनीयः इति नोक्तमासीत्। शीघ्रम् उच्यताम्। कयापि न शक्यते। महोदय न श्रूयते। वाच्यपरिवर्तनं कुर्वन्तु अस्य वाक्यस्य। अत्र क्रियापदे किं परिवर्तनं भवति इति मया लिखितमस्ति बभूवे इति। तर्हि अन्यत्र सर्व परिवर्तनं भवति न वा इति उच्यताम्।
न श्रूयते महोदय। हाँ? भला चलतु। अधुना श्रूयते? आं श्रूयते। आम तर्हि किमुक्तं कार्यं दत्तं तत् न क्रियते? मया उक्तं दृश्यते वा स्क्रीन्? आं दृश्यते। एवं तत्र एतस्य वाक्यस्य वाच्यपरिवर्तनं करोतु। कर्मणि किं भवति इति कर्मणि एतत् मया अत्र बभूव इति क्रियापदे यत् परिवर्तनं कर्तव्यमासीत् महोदय, तत् कृतमस्ति। उच्यतं तर्हि कृतं चेत् भीमकान्तैः नृपगुणैः एवं उपजीविनां जातो यादो रत्नैः अर्णवः इव तेनो दिलीपेन अदृश्येन अभिगमेन च बभूवे। तेन दिलीपेन अदृश्येन अभिगमेन च बभूवे। हम्म, एवं अत्र अत्रापि परिवर्तनं स्यात् वस्तुतः, परन्तु बहूनां भिन्नं मतम् अस्ति। अत्रापि परिवर्तनं स्यात् वस्तुतः। अर्णवः यतोहि अर्णवः इत्यस्यापि बभूव इत्यत्र अत्र अन्वयः अस्ति। अर्णवेन इव भवितुं शक्यते। एवम् अर्णवेन इव तेन दिलीपेन अदृश्येन अधिगम्येन च बभूवे इति कर्मणि जातमस्ति। अधुना अस्यैव अत्र तु शत्रुप्रत्ययः भवति वा? शत्रुप्रत्ययान्ततया अस्य प्रयोगः भवति न वा? भवितुं शक्यते। शत्रुप्रत्ययः अत्र भवितुं शक्यते? आं महोदय। न शक्यते। आम्। कथं न कथं न शक्यते। कथं? शक्यते? उच्यतां खलु। एतद् वाक्यं भूतकाले अतीतकाले अस्ति। एवम् अतीतकाले अस्ति। अत्र लट् लकारः नास्ति। लट् लकारः अस्ति चेदेव शत्रुशाणज प्रत्ययो भवतः, अन्यथा न। तर्हि अत्र क्तप्रत्ययः भवितुमर्हति इति क्तप्रत्ययान्ततया परिवर्तनं कुर्वन्तु। क्तप्रत्ययान्ततया अपि च क्तवतु प्रत्ययान्ततया परिवर्तनं भवति। तर्हि अस्यैव वाक्यस्य क्तप्रत्ययान्ततया अपि च क्तवतु प्रत्ययान्ततया परिवर्तनं कुर्वन्तु। अधिकः समयः न बहु नेयः। इत्यस्य तु अप्रत्ययान्तरूपं किं भवति महोदय? कः धातुः अस्ति? बहु इत्यत्र कः धातुः अस्ति? बहु भूधातु। एवं तेन सह तकारः योजनीयः। हा। अस्तु तर्हि भीमकान्तैः नृपगुणैः उपजीविनां यद् रत्नैः अर्णवेन इव तेन दिलीपेन अदृश्येन अभिगमेन च अतीतकाले किं भवति रूपं भूतो? एवं किं भवति? अत्रैव क्लेशः अस्ति। उच्यतां कथं भवति? भूतम् आसीत्। भूतम् अभिगमेन च किं भवति? भूतः आसीत्। भूतः इति न भवति। यतोहि भूधातुः अकर्मकः अस्ति। तर्हि कर्मणि तप्रत्ययः भवति चेत् कर्म एव नास्ति, तर्हि कर्मणि न भवति वस्तुतः तप्रत्ययः। तर्हि कस्मिन् भवति इति चेत् भावे भवति। भावे यदा भवति तदा नपुंसकता एकवचनं च भवति। अतः भूतम् इति। भूतं तर्हि भीमकान्तैः नृपगुणैः
उपजीविनां यादवरत्नैः अर्णवेन इव तेन दिलीपेन अदृश्येन अधिगम्येन च भूतम्। अधुना तवतु प्रत्ययः। नृपगुणैः उपजीविनां यद्रत्नैः अर्णवेन বলছি হিমকান্তैः নৃপগণैः उपजीविनैः अर्णवः इव सः स दिलीपः अदृश्यम् अभिगमं च बहुभवान्। तवतु प्रत्यय कथं करणीयः? श्रूयते किं वा? तप्रत्ययान्तः तप्रत्ययान्तं यद् रूपं भवति भूतवान् शृण्वन्तु। बहुवान् भूतवान् एवम् एवं तप्रत्ययान्तं यद् रूपं भवति भूतवान् शृण्वन्तु। एवं तप्रत्ययान्तं यद् रूपं भवति तेन सह वत् इति योजनीयः। यथा बुधतो तप्रत्यये सति बभूववान् इति रूपं तु प्राप्यते व्याकरणग्रन्थे। न भवति बभूववान् इति न भवति। आमां तर्हि कथम् आनेयं तद् रूपम् इति चेत् तप्रत्ययान्तं यद् रूपं भवति तेन सह वत् इति योजनीयम्। यथा भूधातोः तप्रत्यये सति भूतं भूत इति रूपं भवति तेन सह वत् इति योजनीयः। तेन भूतवत् इति प्रातिपदिकं भवति। तस्य प्रथमैकवचने भूतवान्, स्त्रियां भूतवती इति भवति, नपुंसके भूतवत् भूत एवं यथा रूपं भवति। तर्हि अत्र अधिगम्यश्च भूतवान् इति भवति। अवगम्यते। एवं अत्र शत्रुशानचौ प्रत्ययो न भवतः किन्तु तव्यत् प्रत्ययः अनियर प्रत्ययश्च भवति। अस्तु परश्लोकं पश्यामः। इतः परम् अस्ति अधुना दिलीपस्यैव गुणवर्णना क्रियते। रेखामात्रमपि क्षुण्णात् आमनोर्वर्त्मनः परं न व्यतीयुः प्रजास्तस्य नियन्तुर्नेमि वृत्तयः। रेखामात्रमपि क्षुण्णात् आमनोर्वर्त्मनः परं न व्यतीयुः प्रजास्तस्य नियन्तुर्नेमि वृत्तयः। रेखामात्रम् अपि क्षुण्णात् आमनोः वर्त्मनः परं न व्यतीयुः प्रजाः तस्य नियन्तुः नेमि वृत्तयः। तर्हि कथम् अन्वयः भवति? तस्य नियन्तुः तस्य दिलीपस्य नियन्तुः नेमिवृत्तयः प्रजाः आमनोः वर्त्मनः परं क्षुण्णात् रेखामात्रमपि न व्यतीयुः इति अन्वयः। नियन्तुः तस्य नेमिवृत्तयः प्रजाः आमनोः क्षुण्णात् वर्त्मनः परं रेखामात्रमपि न व्यतीयुः। कथमन्वयः? तर्हि नियन्तुः तस्य नेमिवृत्तयः प्रजाः क्षुण्णात् आमनोः वर्त्मनः परं रेखामात्रम् अपि न व्यतीयुः। तर्हि तस्य प्रजाः तस्य नियन्तुः
नियंता, यः नियंत्रयते सः नियंता भवति। यथा रथे सारथिः नियंता भवति, एवं अत्र दिलीपः नियंता अस्ति, प्रजानां सः नियंता अस्ति। एवं तस्य नियन्तुः नेमिवृत्तयः प्रजाः। नेमिवृत्तयः, नेमि नाम किं चक्रधारा। एवं चक्रधाराणां वृत्तिः नाम व्यापारः इव व्यापारः यासां ताः नेमिवृत्तयः। अवगतम्? चक्रधाराणां वृत्तिरव वृत्तिर्यासां ताः नेमिवृत्तयः। ते एव प्रजाः। अत्र उपमा अस्ति, वस्तुतः रूपकम् अस्ति। ते नेमिवृत्तयः प्रजाः। नेमिवृत्तयः नाम नेमिवृत्तय इति रथचक्रम्, चक्रधाराणां वृत्तिरिव वृत्तिर्यासां ताः नेमिवृत्तयः। ताः काः? ताः प्रजाः। तर्हि तस्य नियन्तुः दिलीपस्य नेमिवृत्तयः प्रजाः। नेमिवृत्तयः नाम रथचक्रस्य यथा गतिः व्यापारः, तथा एव व्यापारः गतिः यासां ताः नेमिवृत्तयः प्रजाः। आमनोः क्षुण्णात् वर्त्मनः परं रेखामात्रमपि न व्यतीयुः। आमनोः नाम मनुम् आरभ्य, वैवस्वतो मनुर्नाम माननीयो मनीषिणाम् इति तत्र श्लोकेन उक्तमस्ति यत् क्षितीश्वराणां पृथिवीश्वराणां मनुः एव आद्यः आसीत्, आद्यः राजा आसीत्। एवं मनुना पृथिव्यां मनुसंहिता इति अस्माभिः ज्ञायते। तर्हि अस्मिन् जगति कथं स्थातव्यं, किं करणीयं, किञ्च न करणीयम् इत्यस्मिन् इति सर्व विषये तेन नियमः कृतः अस्ति। इति यः नियमकर्ता तस्य समये तु नियमानां सम्यक्तया पालनं भवति इति अस्माभिः सम्प्रति अपि ज्ञायते। यथा अधुना अस्माकं राजा अस्ति, नाम प्रधानमन्त्रिणः सन्ति नरेन्द्र मोदी महाभागाः। अधुना तैः यथा कश्चित् नियमः क्रियते चेत् तस्य नियमस्य तु तस्य समये सम्यक्तया पालनं भवति एव। यथा 370 येन कृतम् आसीत् तस्य समये तस्य पालनं सम्यक्तया एव भवति स्म, परं तस्य सम्पूर्णतया सः विधिः न प्रयुक्तः सम्प्रति यथा। एवं किं भवति, यः नियमं करोति तस्य समये तु नियमस्य पालनं सम्यक्तया भवति, परम् एव तस्य परिवर्तनं भवति एवं दृश्यते। परन्तु एवं मनुना स्वशासन समये स्वशासनकाले ये नियमाः कृताः तादृश नियमान् प्रजाः सर्वदैव पालयन्ति स्म। परन्तु सम्प्रति अपि ते प्रजाः तत् पालयन्ति इति वदति। किम्? आमनोः, मनुम् आरभ्य क्षुण्णात् नाम अभ्यस्तात्, क्षुण्णात् नाम अभ्यस्तात्, आचार पद्धतेः अध्वनश्च परम, क्षुण्णात् नाम अभ्यस्तात्, प्रहिताच्च वर्त्मनः नाम आचार पद्धतेः अध्वनः। आचार पद्धतेः यः मार्गः मनुना प्रोक्तः आसीत् तं मार्गं तस्मात् मार्गात् परं रेखामात्रमपि, रेखा परिमाणं यस्य तत् रेखामात्रं नाम रज्जु परिमितमपि ते ताः प्रजाः न व्यतीयुः, न निष्क्रान्तवत्यः, न निष्क्रान्तवत्यः, न परित्यक्तवत्यः।
रेखामात्रमपि न परित्यक्त वत्यः ताः प्रजाः तस्य नाम अधुना पुनः उच्यते तस्य नियन्तुः नाम नियन्तुः नियन्ता सम्प्रति दिलीपः तर्हि तस्य दिलीपस्य प्रजाः कीदृशाः प्रजाः इति चेत् कीदृश्यः प्रजाः इति चेत् नेमिवृत्तयः प्रजाः रथचक्रमिव ते प्रजाः नाम यथा रथचक्रं सुसारथिना प्रवर्तितं रथं सुसारथिना कुशलसारथिना प्रेरिताः रथनेमयः रथचक्राणि तत् मार्गस्य मार्गं किंचिदपि न परित्यजति नाम विमार्गं न भवन्ति तानि चक्राणि विमार्गं न भवन्ति तद्वदेव नेमिवृत्तयः ताः प्रजाः मनुम् आरभ्य मनोः परं मनुना प्रदर्शित मार्गात् परं किमपि रेखामात्रमपि किमपि नाम रेखामात्रमपि नाम किंचित् अपि न परित्यक्तवान् इत्यर्थः रेखामात्रमपि क्षुण्णात् आमनोर्वर्त्मनः परं न व्यतीयुः प्रजास्तस्य नियन्तुर्नेमिवृत्तयः अत्र आमनोः इत्यत्र मनोः नाम मनुम् आरभ्य अभिविधि अर्थे अत्र आङ् इति अस्ति अस्माभिः आङ् विषये दृष्टमस्ति तत्र मर्यादा अपि च अभिविधि इति आङ्ः अर्थद्वयम् तत्र क्वचित् अभिविधि अर्थे भवति क्वचित् मर्यादा अर्थे भवति उभयत्रापि समासः भवितुम् अर्हति वस्तुतः अत्र नित्यसमासः स्यात् परन्तु नित्यसमासः न भवति विभाषा इति अधिकारः अस्ति सा भिन्ना कथा अत्र यदि समासः स्यात् तर्हि तत् समस्तं पदम् अव्ययं स्यात् अत्र पश्यतु आमनोः इति अस्ति अत्र क्षुण्णात् पंचमी एकवचनम् अस्ति ततः परम् आमनोः इति अस्ति अत्र आमनोः इत्यत्र मनोः इत्यत्र पंचमी अस्ति अतः अत्र पंचमी अस्ति चेत् आमनोः इति पृथगेव वाक्यम् अस्ति समस्त पदमिति नास्ति तर्हि अस्मिन् वाक्ये कति पदानि इति पृच्छ्यते चेत् रेखामात्रम् इति एकं पदम् अपि इति एकं पदं क्षुण्णात् इति अपरं पदम् आ इति अपरं पदं मनोः इति अपरं पदं वर्तमनः इति अपरं पदं परम् इति अपरं पदम् एवं स्वीकार्यम् आमनोः इति पृथक् पदं नास्ति सम्पूर्णमेकं पदं नास्ति आमनोः इति कुतः यदि समासः स्यात् एकपदं स्यात् तर्हि आमनोः इति आमनु इति स्यात् आमनु इति अव्ययम् प्रति परन्तु अत्र विभक्तिः दृश्यते तस्मात् आमनोः इति आ इति पृथक् पदमस्ति मनोः इति पृथक् पदमस्ति मनुम् आरभ्य इत्यर्थः मनुसमये यथा ताः प्रजाः नियमपरिपालनाय दृढबद्धाः तद्वत् अस्य समयेपि ताः प्रजाः तथा सन्ति इति दर्शयति रेखामात्रमपि क्षुण्णात् आमनोर्वर्त्मनः परं न व्यतीयुः प्रजास्तस्य नियन्तुर्नेमिवृत्तयः इतः परम् अस्ति प्रजानामेव भूत्यर्थं शताभ्यो गुलिमग्रहीत रसं रविः अत्रापि वाच्य परिवर्तनं भवति
परिवर्तनं कथं भवति? व्यक्तिः महोदय कोणस्य किं भवति? व्यतियुः इत्यत्र किण् इति धातुः अस्ति। इड् धातुः कथं भवति इति चिन्त्यताम्। किं प्रश्नः कः अस्ति? कर्मणि न श्रूयते। एवम् अस्य कर्मणि किं भवति इति उच्यताम्। अत्र बि इति अति इति उपसर्गद्वयमस्ति, ततः इण् धातुः अस्ति। तर्हि उपसर्ग विषये चिन्ता न कार्या, यतोहि उपसर्गाणां योगः धातोः रूपात् अनन्तरं भवति। यथा चिन्त्यताम्, आगच्छति इति अस्माभिः श्रुतमस्ति न वा? आगच्छति इत्यत्र आ इति उपसर्गः अस्ति, गम् इति धातुः अस्ति। यदा धातुरूप प्रक्रिया क्रियते, प्रक्रिया इति ज्ञायते, अहं चिन्तयामि ज्ञायते प्रक्रिया कथं भवति इति। संस्कृतमेव पठितवत्यः चेत् अवश्यं ज्ञायते इति अहं चिन्तयामि। प्रक्रिया कथं भवति? गच्छति इति रूपं कथं भवति? लट्टि। एवं तथा प्रक्रिया भवति। एवं पश्यतु, आगच्छति इत्यत्र कथं प्रक्रिया अस्ति? तत्र आगम इति ततः परम् आगम इति तकारः अत्र आगच्छति मकारस्य स्थाने, ततः परं पूर्वं तकारः आगच्छति, तस्य च तकारः भवति, ततः परं तीप् आगच्छति, गच्छति इति भवति। इति एका प्रक्रिया अस्ति। अपरा एका प्रक्रिया अस्ति। अत्र तु परिवर्तनं सम्यक्तया न दृश्यते, परन्तु यदि नाम यथा प्रक्रिया क्रियते, आगच्छति इत्यत्र आगम प्रक्रियायां यथा लिख्यते अस्माभिः, किं लिख्यते? गम ति, ततः परं गम शक्ति, एवं अस्माभिः प्रक्रिया क्रियते खलु। ततः परं एवं गम छ ति अ ति, एवं अस्माभिः प्रक्रिया क्रियते खलु। ततः परं अधुना आगच्छति इत्यस्य प्रक्रिया कथं कार्यं? मया यथा दर्श्यते गम ति, गम शक्ति, गम अति, गच्छति, ततः परम् आकारेण सह योगः, ततः परम् आगच्छति इति एका प्रक्रिया अस्ति। इत्थमपि भवितुम् अर्हति। अपि च अत्र पश्यतु, आ इति अस्माभिः आदौ एव योज्यते इत्यपि भवितुम् अर्हति। तर्हि अनयोः कतरः साधु इति चेत् आदौ धातोः रूपं करणीयं, ततश्च उपसर्गेण सह योगः भवति। आदौ धातुना सह उपसर्गस्य योगः, ततः परं प्रक्रिया इति नास्ति, इति न स्वीक्रियते।
सः न सिद्धान्तपक्षः। सिद्धान्तपक्षः कः तर्हि आदौ धातोः सम्पूर्ण प्रक्रिया भवति ततः परम् उपसर्गेण सह योगो भवति। इत्थं यदि न स्वीक्रियते तदा दोषः अस्ति। कथं दोषः अस्ति? पश्यतु, यदि अत्र दोषः सम्यक्तया न ज्ञायते दोषः अस्ति न वा, परन्तु लङ् लकारे चिन्त्यताम्। लङ् लकारस्य रूपं किं भवति? अगच्छत् इति। एवं यदि अस्माभिः आगम इति स्वीक्रियते ततः परं लङ् लकारस्य स्थाने ति इति तिष्ठति, ततः परं ति इत्यस्य त इति भवति। अत्रापि आगम शप् आगच्छति, ततः परं तकारः तिष्ठति। अतः परम् अत्र लङ् लकारे अकारः एकः श्रूयते, अकारः भवति। तर्हि अत्र अकारः आगच्छति न वा इति तत्र विषय द्वयमस्ति। यदि धातुः अजन्तः अस्ति तर्हि लङ् लकारे तस्य धातोः आदौ आकारः आगच्छति। यदि धातुः अजन्तः अजादिः अस्ति तर्हि अधुना पश्यतु आगम इति अस्ति। अधुना आगम इति किम् अस्ति? अजादि अस्ति। तर्हि अत्र यदि अजादि धातुः अस्ति तर्हि लङ् लकारे सति तस् धातोः पूर्वम् आकारः आगच्छति। आकारः आगच्छति चेत् आकारः एव भवति, तथा क्लेशः नास्ति। आकारे क्लेशः नास्ति। यदि अधि इति भवति तर्हि क्लेशः अस्ति। अधि, अधुना अधिगम लङ् ति इति अस्ति। अधिगम इति अजादि धातुः अस्ति। अजादि धातुः भवति चेत् तस्य लङ् लकारे सति आदौ आकारः आगच्छति। आकारः आगच्छति तर्हि यदि अजादिः नास्ति हलादि अस्ति तर्हि अकारः आगच्छति। अतः एव अस्माभिः अगच्छत् इति पठ्यते, अध्यगच्छत् इति पठ्यते। यदि आदौ एव उपसर्गस्य योगः तदा धातुः अजादि भवति। अजादि भवति चेत् तत्र आकारः आगच्छति। आकारः आगच्छति चेत् एवं भवति। अधुना आकार अकारेण आकारः भवति, तदा आदि अधिगच्छति इति रूपं भवति। परन्तु किं रूपं साधु? अध्यगच्छति, अध्यगच्छत्, अध्यगच्छत् इति रूपं साधु अस्ति। अध्यगच्छत्। अतएव आदौ धातोः रूपं किमस्ति तद् द्रष्टव्यमस्ति। लङ् लकारे धातोः रूपम् अस्ति अगच्छत्, तेन सह अधुना अधि इति उपसर्गस्य योगः, तदा अत्र सन्धौ सन्धि भवति, ततश्च अध्यगच्छत् इति रूपं भवति। एवं तद्वदेव अत्र बि अति इति, एतत् सर्वं प्रक्रियार्थम्, एतत् अस्माकं कार्यं नास्ति। अत्रापि बि अति इण् इति धातुः अस्ति। इण् धातोः अधुना कर्मणि कथं रूपं भवति इति अस्माभिः द्रष्टव्यं। यथा रूपं भवति ततश्च बि अति इत्यनयोः सह योगः करणीयः, इत्याभ्यां सह योगः करणीयः। तर्हि इण् धातोः कर्मणि कथं रूपं भवति इति ज्ञातव्यमस्ति। सरल एव अस्ति। इण् धातोः अस्माभिः किं ज्ञायते? यकारः युज्यते ततश्च ईयते। अत्र दीर्घः भवति, ईयते। अत्रापि सवर्ण दीर्घः, तर्हि बि अति ईयते, ईयते, ईयन्ते, ईये एवं भवति। लटि भवति। तर्हि कथं भवति?
तस्य नियन्तुः नेमिवृत्तिभिः प्रजाभिः वृत्तिभिः प्रजाभिः आमनोः क्षुण्णात् वर्तमानः परं रेखामात्रमपि न व्यतीये इति भवति। अस्तु, इतः परमस्ति प्रजानमेव भूत्यर्थं शताभ्यो बलिमग्रहीत् सहस्रगुणमुत्स्रष्टुम् आदत्तैः रसं रविः। सः दिलीपः पुनः कीदृशः आसीत् इति चेत् उच्यते सः प्रजाभ्यः बलिं नाम करग्रहणं कुर्वन्ति स्म। बलि इत्युक्ते करग्रहणं, टैक्स। सः प्रजाभ्यः बलिम् गृहीतवान्। किमर्थं गृहीतवान्? तर्हि प्रजानामेव भूत्यर्थं। भूतिः नाम वृद्धि, भूतिः नाम वृद्धि इति। प्रजानामेव भूत्यर्थं, वृद्ध्यर्थं, अभिजात्यार्थं सः ताभ्यः बलिम् अग्रहीत्, सः ताभ्यः करग्रहणं कृतवान्। कथं? यथा सहस्रगुणमुत्स्रष्टुम् आदत्तैः रसं रविः। रविः समुद्रात् पृथिव्याः वा रसम् आदत्ते। तत् रसं सः कथम् आदत्ते? सहस्रगुणमुत्स्रष्टुम्, सहस्रगुणतया प्रत्यर्पयितुं सः तथा रसम् आदत्ते। यथा सूर्यः रसम् आदत्ते, ततः परं वृष्टिकाले ततः सहस्रगुणतया, सहस्रगुणं नाम अत्र वस्तुतः सहस्र अधिकमिति न, जलस्य गुणगत परिमाणं नाम गुणगत मानं तेन परिवर्तते सूर्येण। अतः स दिलीपः प्रजानामेव भूत्यर्थं वृद्ध्यर्थं बलिमग्रहीत्, करग्रहणं कृतवान्। यथा सहस्रगुणमुत्स्रष्टुम् आदत्ते रसं रविः। उत्स्रष्टुं नाम रविः सहस्रं गुणाः यस्मिन् कर्मणि तद् यथा तथा सहस्रगुणं सहस्रधा उत्स्रष्टुं दातुं। सहस्रधा दातुम्, उत्स्रष्टुं नाम सहस्रधा, सहस्र प्रकारेण दातुं। वस्तुतः अत्र सहस्र प्रकारेण दातुम् इति न अर्थः, परन्तु तस्य मानपरि नाम क्वालिटी, यत् जलं बाष्पीभूय गच्छति ततः परं वृष्ट्या यत् पुनः नीचैः आगच्छति तत् जलं तत्र किं तस्य क्वालिटी सम्यक् भवति इति अत्रैव विवक्षा। अस्माभिः दृष्टमस्ति प्राङ्गणादिषु यथा जलं दीयते, कृत्रिमजलं क्वचित् कुतश्चित् आनीय दीयते, तदा वृक्षाणां वृद्धिः सम्यक् न भवति। परन्तु वर्षायां पश्यन्तु सर्वत्रैव वृक्षाणां यथा वृद्धिः भवति तदा अन्यत्र न भवति, वर्षा ऋतौ यथा भवति। एवं सूर्येण किं क्रियते? तज्जलमेव स्वीकृत्य तत्र गुणयोजनं मात्रं क्रियते। तदेव सहस्र गुणमुत्स्रष्टुं नाम सहस्रधा उत्स्रष्टुं दातुं सः रसम् आदत्ते, रसं स्वीकरोति। अन्यथा पृथ्वीतः एवं व्याख्यानं करणीयम्, अन्यथा
पृथिवीतः सः यावत् जलं नयति तावदेव सः प्रत्यर्पयति खलु। अन्यथा सहस्रगुणाधिकम् अत्र टीकादिषु लिख्यते सहस्रगुणाधिकं वर्षति, परन्तु सहस्रगुणाधिकं यदि वर्ष्यते तर्हि प्लावनं स्यात्। अतः यावत् स्वीकरोति तावदेव सः ददाति, परन्तु तत्र अधिकतया गुणाः योज्यन्ते। यथा सः समुद्रात् जलं स्वीकरोति, समुद्रजले सागरजले लवणं तिष्ठति, अपि च पेयं तत् जलं न पानयोग्यं नास्ति। अतः परन्तु वृष्टिः यदा भवति तत् जलं पानयोग्यं भवति। अतः एव उच्यते सहस्रगुणमुत्सृष्टम् आदत्ते रसं रविः। तस्मिन् जले तेन गुणाः योज्यन्ते तावदेव। अधुना प्रदूषणकारणात् तज्जलं साक्षात् पातुं न शक्यते, तथापि समुद्रजलापेक्षया तु सम्यक् अस्ति। एतदेव उच्यते अत्र प्रजानामेव भूत्यर्थं शताभ्यो बलिमग्रहीत् सहस्रगुणमुत्सृष्टुम् आदत्तैः रसं रविः। रविः सूर्यः। पश्यन्तु श्लोकार्थः अवगम्यते न वा एकवारं? अत्र भूत्यर्थं नाम भूत्यै इति भूत्यर्थम् अत्र नित्यसमासः भवति। भूत्यर्थं चतुर्थी समासः अस्ति। पूर्वश्लोकार्थः अवगतः? अस्तु। अपरः श्लोकः अस्ति सेनापरिच्छदस्तस्य द्वयमेव अर्थसाधनं शास्त्रेषु आकुण्ठिता बुद्धिर्मोर्बी धनुषि चातता। सेना परिच्छदः, सेना अपि च परिच्छदः, सेना एव परिच्छदः, तस्य द्वयमेव अर्थसाधनं। सेना नाम चतुरङ्गबलम्, अपि च परिच्छदः उपकरणम्। अत्र बभूव इति क्रियायाः अध्याहारः क्रियते, तेन सेना परिच्छेदः बभूव, तस्य दिलीपस्य सेना एव उपकरणं बभूव। पूर्वश्लोकात् एव अत्र बभूव इति क्रियापदस्य अध्याहारः क्रियते, तेन सेना परिच्छदः तस्य दिलीपस्य सेना एव परिच्छदः बभूव। तस्य च दिलीपस्य द्वयमेव अर्थसाधनमासीत्। द्वयमेव अर्थसाधनमासीत्। अर्थसाधनं नाम प्रयोजन साधनं प्रयोजन निर्वर्तकम् इति तस्य द्वयमासीत्। किम्? एका शास्त्रेषु आकुण्ठिता बुद्धिः, अपरा च मोर्बी धनुषी मोर्बी चातता आतता इति नास्ति।
आतता इति अस्ति आतता। तस्य द्वयमेव अर्थसाधनमासीत् अर्थनिर्वर्तकमासीत्। एका शास्त्रेषु अकुण्ठिता बुद्धि। अकुण्ठित नाम अव्यवहिता बुद्धिः। शास्त्रेषु अकुण्ठिता अव्यवहिता बुद्धिः। पुनः मोर्बी धनुषी चातता। धनुषी आतता नाम आरोपिता मोर्बी। मोर्बी नाम ज्या। ज्या इति तत् सूत्र निर्मितं यद् अस्ति तत् ज्या इति उच्यते। धनुषी यस्मिन् बाणम् आरुह्य तत् निक्षेपः भवति बाणस्य, सा एव ज्या इति उच्यते। तद् वस्तु ज्या इति उच्यते। तस्यैव मोर्बी इत्यर्थः। तर्हि धनुषी आदता आरोपिता ज्या अपि च शास्त्रेषु अकुण्ठिता बुद्धिः इति द्वयमेव तस्य अर्थसाधनम् अर्थनिवर्तकम् आसीत्। प्रयोजननिवर्तकम्। क्वचित् प्रयोजनं किमपि प्रयोजनम् अस्ति चेत् तत् प्रयोजनं तस्य शास्त्रनिष्ठ अकुण्ठित बुद्ध्या निष्पादयितुं शक्यमासीत्। तादृशं प्रयोजनम्। अपि च धनुषी च आतता आरोपिता उर्बीज्या अपि इति अपरं तस्य अर्थसाधकमासीत्। नाम सः द्वाभ्यामेव अर्थसाधनं करोति स्म। एकं शास्त्रेषु अकुण्ठिता बुद्धि तया शास्त्रेषु अकुण्ठितया बुद्ध्या अपि च धनुषी आततया आरोपितया मूर्व्या ज्यया नाम विद्यया अपि च शस्त्रेण अपि च शास्त्रेण इति द्वाभ्यामेव सः अर्थसाधनं निष्पादयति स्म। तस्य सेना एव परिच्छेद उपकरणं बहुव इति अस्य श्लोकस्य अर्थः। राज्ञः दिलीपस्य सैन्यं तु छत्र चामरादिवत् शोभार्थमेव। सेना परिच्छेदः नाम उपकरणं नाम तत् शोभार्थमेव आसीत्। सेना तस्य शोभार्थमेव आसीत्। सेनायाः कार्यं किमपि नासीत्। कुतः कार्यं किमपि नासीत् इति चेत् सः स्वयमेव एकाकी एव समर्थः आसीत् सर्व अर्थसाधने। अतः तस्य सेना परिच्छेदः एव आसीत्। नाम केवलं शोभनार्थं तत् सज्जनार्थमेव नाम सज्जीकरणाय एव सेना आसीत्। सः कार्यं तु स्वयमेव साधयति। शोभार्थमेव तस्य सेना आसीत् इति उच्यते। सेना परिच्छेदस्तस्य द्वयमेव अर्थसाधनं। यतः सः बुद्ध्या एव यत्किञ्चित् कार्यं करोति, यत् बुद्ध्या न सम्भवति तत् बलेन। अतः सेना परिच्छेदस्तस्य द्वयमेव अर्थसाधनं। शास्त्रेषु अकुण्ठिता बुद्धिर्मोर्बी धनुषी चातता। अकुण्ठिता बुद्धि शास्त्रानुसारिणी बुद्धि इति। अपरः श्लोकः अस्ति अर्पिता इति नाम्ना काचित् आगता अस्ति। तस्याः नाम किमिति महोदय अहं सुपर्णा अस्मि। मम फोन् स्विच् आफ् जातं। दूरवाणी स्विच् आफ् जाता इत्यर्थम्। अस्तु तर्हि अपरः श्लोकः अस्ति तस्य संवृतमन्त्रस्य गूढाकारेङ्गितस्य च फलानुमेयः प्रारम्भः प्राक्तना इव।
तस्य संवृतमन्त्रस्य गूढाकारेङ्गितस्य च फलानुमेयाः प्रारम्भाः संस्काराः प्राक्तनाः इव। तस्य संवृतमन्त्रस्य गूढाकारेङ्गितस्य च फलानुमेयाः प्रारम्भाः संस्काराः प्राक्तनाः इव। अन्वयः कः अस्ति? संवृतमन्त्रस्य तस्य संवृतमन्त्रस्य गूढाकारेङ्गितस्य तस्य प्रारम्भाः प्राक्तनाः संस्काराः इव फलानुमेयाः आसन्। प्रारम्भाः प्राक्तनाः संस्काराः इव फलानुमेयाः आसन्। तर्हि तस्य संवृतमन्त्रस्य संवृतं मन्त्रं यस्य सः संवृतमन्त्रः नाम संवृतं नाम गुप्तं गोपायितं। तर्हि मन्त्रं नाम विचारः, मन्त्रः इत्यस्य विचारः इत्यर्थः। तर्हि संवृतः मन्त्रः यस्य सः संवृतमन्त्रः तस्य संवृतमन्त्रस्य संवृतमन्त्रस्य नाम गुप्तविचारस्य, गुप्तः विचारः यस्य सः गुप्तविचारः। तादृशस्य गुप्तविचारस्य अपि च गूढाकारेङ्गितस्य च आकारश्च इंगितञ्च इति आकार इंगिते गूढे आकार इंगिते इंगितश्च इति आकार इंगितौ गूढौ आकार इंगितौ यस्य सः गूढाकारेङ्गितः तस्य गूढाकारेङ्गितस्य गूढं नाम तस्यापि गोपायितं रक्षितम् इत्यर्थः। आकारः इंगितश्च यस्य गूढं रक्षितं गोपायितम् अस्ति। नाम आकारः नाम शोक हर्षादि अत्र उच्यते। शोक हर्षादि सूचकः भ्रुकुटी मुखरागादि आकारः इंगितं च चेष्टितं। नाम अस्माभिः दुःखम् अनुभूयते चेत् तादृशं तस्य दुःखस्य कश्चित् आकारः अस्माकं मुखे एव दृश्यते। सुखे सुखम् अनुभवामश्चेत् सुखस्य अपि कश्चित् चित्रं किञ्चित् चित्रम् अस्माकं मुखे दृश्यते एव। सः एव आकारः इति उच्यते, परन्तु राज्ञः दिलीपस्य मुखे तथा आकारः नासीत्, गोपायितमासीत्। अन्तः किं प्रचलति तत् मुखं दृष्ट्वा न ज्ञातुं न शक्यते, न अनुमातुं शक्यते। अपि च इंगितमपि, इंगितं नाम चेष्टितं हृदयगत विकारः सः इंगितम् इति उच्यते। तद् इंगितं चेष्टितमपि तस्य गोपायितं लुकायितं रक्षितमासीत्, तदपि केनापि ज्ञातुं न शक्यते। एवं सः गूढाकारेङ्गितः अपि च संवृतमन्त्रः तस्य संवृतमन्त्रस्य गूढाकारेङ्गितस्य च प्रारम्भः इत्यस्य कः अर्थः? सामाद्युपाय प्रयोगः। प्रारम्भ इत्यस्य अर्थः उच्यते सामाद्युपाय प्रयोगः। नाम किमपि कार्यस्य प्रारम्भः भवति चेत् तादृश तत् कार्य प्रारम्भः प्राक्तनः संस्काराः इव फलानुमेयः। नाम अस्माभिः सम्प्रति किमपि कार्यं क्रियते चेत् तत् कार्यं संस्कारजन्यमेव अस्ति इति अस्माभिः कश्चित् संस्कारः पूर्वम् आसीत् अस्माकम् इति अनुमीयते। यथा जातस्य बालकस्य स्तन्यपानम् अस्माभिः अनुमीयते यत् पूर्वजन्म संस्कारः अयम् इति। कार्यं दृष्ट्वा पूर्वजन्म संस्कारः कश्चित् आसीत् इति अस्माभिः अनुमीयते न वा? तर्हि कार्यं दृष्ट्वा प्राक्तनाः केचन संस्काराः आसन् इति अस्माभिः यथा अनुमीयते, तद्वदेव तस्य गूढाकारेङ्गितस्य संवृतमन्त्रस्य प्रारम्भाः फलानुमेयाः आसन्। फलं दृष्ट्वा एव अनुमातव्याः यत् तस्य प्रारम्भाः एवम् आसन्। यथा सः मनसि एवं चिन्तयति स्म इति तस्मिन् समये ज्ञातुं न शक्यते। यथा कार्यनिष्पत्तिः फलनिष्पत्तिः भवति तदा एव ज्ञातुं शक्यते यत् अयं तथा चिन्तितवान् आसीत् इति। अस्माभिरपि तथा एव करणीयम्। अस्माभिः किं क्रियते सम्प्रति? आदौ एव किमपि कार्यं कर्तुम् आरभ्यते चेदेव तस् आरम्भे एव सर्वम् उच्यते, परन्तु सः तथा नासीत्। फलं दृष्ट्वा एव अनुमीयते यत् अयम् एवं कृतवान् स्यात् इति। यथा प्राक्तनाः संस्काराः
अवगतम् यथा परीक्षायां सम्यक्तया कृतकार्यस्य सम्यक् अङ्कान् लब्धवान् चेत् तेन तादृश अङ्केन एव ज्ञातुं शक्यते यत् सः स्वयं सम्यक्तया पठितवान् परिश्रमः सम्यक् कृतः इति ज्ञातुं शक्यते परन्तु तत् अकृत्वा अस्माभिः स्वयमेव स्ववचसा एव स्वगुणकीर्तनं क्रियते तथा न भवितव्यम् इति दिलीपः तथा नासीत् इति उच्यते तत्र फलानुमेयाः प्रारम्भः आसन् अवगतः तस्य संवृतमन्त्रस्य गूढाकारेङ्गितस्य च फलानुमेयः प्रारम्भः संस्कारः प्राक्तना इव अपरः श्लोकः अस्ति श्लोकार्थः नावगम्यते चेत् उच्यताम् प्रतिपदस्य अर्थः अपि नावगम्यते चेत् जुगोपमात्मानमतरस्तो भेजे धर्ममनातुरः अगृह्णुराददे स्वर्थम असक्तः सुखमन्वभूत् जुगोप आत्मानम् अतरस्तः भेजे धर्मम अनातुरः अगृह्णुः आददे सह अर्थम असक्तः सुखम अन्वभूत् अनु अभूत् इति अन्वभूत् अत्रापि पश्यतु अनु इति उपसर्गः अस्ति अभूत् इति क्रियापदम् अस्ति आदौ क्रियापदस्य निष्पत्तिः ततः उपसर्गेण सह योगः इति अन्वभूत् सः जुगोप नाम रक्षितवान् इति गूप धातोः गूप इति गूपु रक्षायाम् इति धातुः अस्ति तस्य धातोः लिटि जुगोप इति रूपं भवति सः आत्मानं जुगोप रक्षितवान् गोपायितवान् इति आत्मानं कः गोपायति कः रक्षयति यः भीतः भवति त्रस्तः भवति परन्तु अयम् अत्रस्तः एव आत्मानं जुगोप रक्षितवान् सः अत्रस्तः सन् आत्मानं जुगोप अनातुरः धर्मं भेजे धर्माचरणम् अस्माभिः कदा क्रियते कदा ईश्वरनाम्नि जपः क्रियते ईश्वरनाम्ना जपः क्रियते यथा शरीरं सम्यक् न भवति तदा एव ईश्वरः अस्माभिः अधिकतया ईश्वरः अस्माकं मनसि आगच्छति तर्हि यद् नाम किमपि कारणं विना अस्माभिः किमपि कार्यं न क्रियते इति ईश्वरनाम्नि अपि अस्माभिः कारणानुसन्धानं क्रियन्ते अस्माभिः कारणानुसन्धानं क्रियते परन्तु सः कथमासीत् सः अनातुरः सनेव धर्मं भेजे धर्माचरणं कृतवान् अनातुरः आतुरः इति रोगी अनातुरः अरोगी अरुग्णः सनेव सः धर्मं भेजे धर्माचरणं कृतवान् एवं अत्रस्थः सन् आत्मानं जुगोप अनातुरः सन् धर्मं भेजे अपि च अगृह्णुः सः अर्थम् आददे नाम संचयं कृतवान् अर्थस्य संचयं सः कृतवान् कथम् अगृह्णुः गृह्णुः नाम लुब्धः न गृह्णुः इति अगृह्णुः इति अलुब्धः अलुब्धः सन् एव सः अर्थसञ्चयं कृतवान् अपि च असक्तः सन् एव सुखम् अन्वभूत् सः सुखमपि अनुभूतवान् कथं सुखम् अनुभूतवान् इति असक्तः सन् एव सः सुखम् अनुभूतवान् अवगम्यते असक्तः सन् एव सः सुखम् अनुभूतवान्
इति अत्र उच्यते अजुगोप आत्मानम् अत्रस्थः भेजे धर्ममनातुरः अगृध्नुरादते स्वर्धम् असक्तः सुखमन्वभूत्। असक्तः नाम आसक्तिरहितः, आसक्तिरहितः एव सुखम् अनुभूतवान्। अपरः श्लोकः अस्ति ज्ञाने मौनम् ज्ञाने मौनम क्षमा शक्तौ त्यागे श्लाघा विपर्ययः गुणा गुणानुबन्धित्वात् तस्य स प्रसवा इव। सब पुनः कीदृशः आसीत् इति चेत् तस्य सः तस्य किं ज्ञाने मौनं मौनता आसीत्, शक्तौ क्षमा आसीत्, त्यागे श्लाघा विपर्ययः आसीत्, तस्य च गुणाः गुणानुबन्धित्वात् सप्रसवाः इव आसन् इति अन्वयः। ज्ञाने मौनं क्षमा शक्तौ त्यागे श्लाघा विपर्ययः इत्थं तस्य गुणाः गुणानुबन्धित्वात् सप्रसवाः इव अभूवन्। नाम ज्ञाने, ज्ञानं नाम अत्र ज्ञान शब्दस्य परवृत्तान्तम् इत्यर्थः स्वीकृतः। यह अस्माभिः किं भवति, परवृत्तान्तं ज्ञायते चेत् तत् परवृत्तान्तम् अपरं यावत् न श्रावयामि तावत् सम्यक् निद्रा न भवति। अतः यदा परवृत्तान्तं किञ्चिदपि गुप्तं परवृत्तान्तं गूढं रहस्यं ज्ञातम् अस्ति तत् तस्मिन्नेव समये झटिति यावत् प्रचारः तस्य न भवति तावत् अस्माकं निद्रा सम्यक् न भवति। अतः ज्ञानं भवति चेत् तस्मिन्नेव विषये मौनता दुर्लभा अस्ति, परन्तु तस्य दिलीपस्य कथम् आसीत्, तस्य ज्ञाने मौनता आसीत्। ज्ञाने सति सः मौनावलम्बनं करोति स्म इति ज्ञाने तस्य मौनता आसीत्। अपि च शक्तौ, शक्तिः नाम प्रतिकार सामर्थ्यम्, शक्तिः नाम प्रतिकार सामर्थ्यं, शक्तिः नाम किंचित सामर्थ्यं, प्रतिकार सामर्थ्यं। यथा बल अस्माभिः सह कलह भवति चेत् तादृश कलहे प्रतिकार सामर्थ्य सत्यपि क्षमाकरणम्, अपकार सहनम्, स्व अपकार सहनम् इति क्षमा उच्यते। एवं दुर्लभोऽयं गुणः, शक्तौ सति क्षमा दुर्लभा, परन्तु तस्य शक्तौ अपि क्षमा आसीत्। अपि च त्यागे श्लाघा विपर्ययः, त्यागः क्रियते चेत् किं भवति, आत्म प्रशंसा भवति, अहंकारः भवति इति प्रशंसा श्रवणे इच्छा भवति, परन्तु तस्य किम् आसीत्, त्यागे श्लाघा विपर्ययः आसीत्। श्लाघा नाम आत्म प्रशंसा, विपर्ययः नाम अभावः। तर्हि श्लाघायाः विपर्ययः अभावः इति
श्लाघा विपर्ययः नाम आत्मप्रशंसा अभावः आसीत्, सः आत्मप्रशंसा श्रोतुं नेच्छति। त्यागे श्लाघा विपर्ययः सः इत्थमपि तस्य गुणाः गुणानुबन्धित्वात् सप्रसवः इव एवं गुणा तस्य एवं एते गुणाः मौनतादयः गुणाः गुणानुबन्धित्वात् विपरीत विपर सप्रसवः इव गुणानुबन्धित्वात् नाम अनुबन्धित्वं सहचारित्वम् इति विरुद्धैः मौन तस्य गुणाः नाम ज्ञानादयः गुणाः गुणानुबन्धित्वात् नाम अत्र द्वितीय गुणानुबन्धी इति शब्दे यः गुणशब्दः अस्ति तेन मौनादयः गुणाः विरुद्ध गुणाः धर्तव्याः एवं गुणाः ज्ञानादयः गुणाः मौनादि विरुद्ध सहचारित्वात् सप्रसवाः नाम सहोदराः इव तस्मिन् आसन् इति अर्थः। ज्ञानादयः गुणाः विरुद्ध मौनादि गुणसहचरितत्वात् सहोदराः इव युगपत् एव तस्मिन् ज्ञानमपि आसीत् मौनता अपि आसीत् क्षमापि आसीत् शक्तिरपि आसीत् त्यागः अपि आसीत् श्लाघा विपर्ययः अपि आसीत् एवं विरुद्ध गुणाः अपि आसन् विरुद्ध गुणाः अपि आसन् एवं एव गुणविरुद्धानां युगपत् एव तस्मिन् समुदायः तेषां समुदायः युगपत् आसीत्। अतः ते गुणाः गुणानुबन्धित्वात् एव सप्रसवाः। यद्यपि ते धर्माः तथापि ते सप्रसवाः सहोदराः इव तस्मिन् आसन्। सहोदराः इव आसन् नाम कुतः उच्यते यतोहि विरुद्धधर्माः विरुद्धगुणाः यतोहि ज्ञानं भवति चेत् तत्र मौनता न तिष्ठति, तर्हि ज्ञानस्य विरुद्धधर्मः मौनता। तद्वदेव क्षमा शक्ति तिष्ठति चेत् क्षमा न तिष्ठति, अतः शक्तेः क्षमा विरुद्धधर्मः। एवं विरुद्धधर्माणामपि तस्मिन् युगपदेव एतेषां गुणानां समुदायः तत्र आसीत्। तर्हि ते गुणाः सप्रसवाः यद्यपि विरुद्धाः तथापि सहोदराः इव भ्रातरः इव आसन् इति अत्र तात्पर्यम्। ज्ञाने मौनं क्षमा शक्तौ त्यागे श्लाघा विपर्ययः गुणानुबन्धित्वात् तस्य सप्रसवा इव इति एतावत्पर्यन्तम् अद्य अस्माकं पाठः। इतः परं परस्मिन् सप्ताहे भवति। गुरुवासरे वर्गः अमितमहोदयेन स्वीक्रियते। परस्मिन् सप्ताहे पुनः गुरुवासरे मम वर्गः। अस्तु तर्हि एतावत्पर्यन्तम्। अस्तु स्थाप्यते तर्हि।